ଆଜି ମାର୍ଗଶିର ମାସ ଗୁରୁବାର। ଆପଣ ମା ଲକ୍ଷ୍ମୀଙ୍କର ଏହି ମନ୍ତ୍ର ଶୁଣନ୍ତୁ ଏବଂ 108 ଥର ଜପ କରନ୍ତୁ, ଧନର ଅଭାବ କେବେ ବି ରହିବନି। ଆସନ୍ତୁ ନା ଶୁଣିବା। या देवी सर्वभूतेषु विष्णुमायेति संस्थिता, नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु विष्णुमायेति संस्थिता, नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु विष्णुमायेति संस्थिता, नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु विष्णुमायेति।